శ్రీ గురుభ్యో నమః, శ్రీ మాత్రే నమః. నవరాత్రుల్లో 5వ రోజు స్కందమాతాదేవి పూజ చేస్తూ ఉంటాం. అయితే స్కందమాతగా ఆ దేవి స్తోత్రాన్ని పఠించడం వల్ల భక్తులు కోరుకున్న కోరికలు నెరవేరడం జరుగుతుంది. అయితే ఈ మంత్రాన్ని మనం కూడా 108 సార్లు మననం చేసుకుని ఆ దేవి అనుగ్రహం పొంది సర్వ కోరికలు నెరవేర్చుకుందాం. సింహాసనగతా నిత్యం పద్మాశ్రితకరద్వయ శుభదాస్తు సదా దేవి స్కందమాతా యశస్విని. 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 సింహాసనగతా నిత్యం। नित्यं पद्माश्रितकरद्वय शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। सिंहासनगता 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 नित्यं पद्माश्रितकरद्वय। शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। सिंहासनगता नित्यं पद्माश्रितकरद्वया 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 शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। सिंहासनगता नित्यं पद्माश्रितकरद्वय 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 शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। सिंहासनगता नित्यं पद्माश्रितकरद्वय। शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। सिंहासनगता नित्यं पद्माश्रितकरद्वया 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 शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। सिंहासनगता नित्यं पद्माश्रितकरद्वय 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 शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। सिंहासनगता नित्यं पद्माश्रितकरद्वय। शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। सिंहासनगता नित्यं पद्माश्रितकरद्वया। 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 शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। ॐ शान्तिः शान्तिः शान्तिः।